ओम नेत्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु स्वार्थिकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 18 पाठः गतपाठः प्रवृत्तः। अस्मिन् 18 पाठे सर्वादौ वयं तत्र देवमनुष्यपुरुषपुरुमर्तेभ्यो द्वितीया सप्तम्योर्बहुलम् इत्यस्य सूत्रस्य उदाहरणानि साधितवन्तः। एतेन त्राप्रत्ययः देवादिभ्यः भवति, द्वितीयान्तेभ्यः सप्तम्यन्तेभ्यः। देवत्रा वन्दे, देवत्रा रमे, एवमेव मनुष्यत्रा, पुरुषत्रा, पुरुत्रा, मर्त्यत्रा इत्यादीनि उदाहरणानि तत्र साधितानि। तत्र उक्तं बहुलोक्तेः अन्यत्रापि भवन्ति। बहुत्रा जीवतो मनः। ततः अव्यक्तानुकरणाद् व्यजवरार्धादनितौडाच् इति सूत्रं पठितम्। तत्र स्वयमेव पदच्छेदः मूले ग्रन्थकारेण बोधितः। द्व्यच् अवरम् अर्थात् न्यूनम्, अवरम् अर्थात् न्यूनं, न तु ततो न्यूनम्, अनेकाचिति यावत्, तादृशम् अर्धं यस्य तस्मात् डाच् स्यात् कृभ्वस्तिभिर्योगे। ततः डाचि विवक्षिते द्वे बहुलम् इति वार्तिकं पठितं। नित्यमाम्रेडिते डाचि इति वक्तव्यम् इति पररूपैकादेशविधायकञ्च वार्तिकं पठितम्। तकारपकारयोः पकारः भवति पटपटा करोति इति रूपं सिद्धं, पटपटा करोति। तत्र प्रत्युदाहरणानि दृष्टानि। अव्यक्तानुकरणात् इति कुतः, ईषत् करोति, अत्र व्यक्ता एव वाक् वर्तते, अतः। द्व्यजवरार्धात् दन्तौडाच् इति कुतः, षत् करोति। अवर इति कुतः नाम अवरतः स्वरद्वयम् अचद्वयं तत्र अपेक्षितम्, अधिकाधिकं तु कियद्वा भवितुमर्हति, अधिकाः कियन्तो वा भवितुमर्हन्ति। अतः तत्र घरटघरटा करोति इत्यत्रापि भवेत्, तदर्थम् अवरग्रहणं कृतं। त्रपटत्रपटा करोति, ततः कश्चन स्वकीयः पक्षः ग्रन्थकारेण उपस्थापितः। अनेकाचः इत्येव सूत्रयितुम् उचितम्। एवं हि डाचि परसप्तम्या एव द्वित्वे सुवचत्वं विधे परसप्तमी एव द्वित्वे सुवचा इति अवधेयम्। ततः अनितौ इति कुतः उक्तम् चेत् पठिति करोति इत्यादौ अपि तत्र डाच् न स्यात्, तदर्थम् इति अस्मिन् सूत्रे विशेषः दृष्टः। तदनन्तरं द्वितीयतृतीयशम्भबीजात् कृषौ इति सूत्रम् अस्माभिः पठितम्। द्वितीयादिभ्यः डाच् स्यात्, क्रियः एव योगे कर्षणे अर्थे इति तस्य अर्थः दृष्टः। बहुलोक्तेः अव्यक्तानुकरणात् अन्यत्र डाचि न द्वित्वम् इति तत्र सिद्धान्तः पठितः। तृतीयं कर्षणं करोति इत्यस्मिन् अर्थे क्रमशः द्वितीया करोति, तृतीया करोति इति रूपद्वयं पठितं। शम्बरब्धः प्रतिलोमार्थे भवति, अतः अनुलोमं कृष्टं क्षेत्रं पुनः प्रतिलोमं कर्षति।
शम्बा करोति इति तत्र रूपं साधितं। बीजेन कर्षति बीजा करोति इति अन्यदपि रूपं तत्र साधितं। चत्वारि अपि उदाहरणानि दृष्टानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः तत्र इत्थं लक्षिताः। आदौ कृषिक्षेत्रे कुलत्थबीजादीनां वापे कृते पुनः बीजैः सह कर्षणं प्रसिद्धं। कर्षात्वत इति सूत्रभाष्यप्रामाण्यात् कृषधातुः शब्दिकरणोऽस्ति, तेन शविकरणत्वात् कृषतीत्येव युक्तम् इति न शङ्कनीयं। न कर्षति इति प्रयोगः यः कृतः तस्यापि साधुत्वं व्याख्यात्रा तत्र प्रकटितम् इति। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयं तद्धितेषु स्वार्थिकप्रकरणस्य अस्य 18 पाठः प्रवृत्तः। अधुना तावत् अस्माकं क्रमे तद्धितेषु स्वार्थिकप्रकरणस्य अस्य 19 पाठः आरब्धो भवति। 19 अन्तिमश्च पाठः इति चिन्तयामि। अस्तु, सूत्रम् अग्रे वर्तते। संख्यायाश्च गुणान्तायाः इति। तत्र संख्यायाः इति पञ्चम्यन्तं पदं भवति। संख्या इति आकारान्तस्य स्त्रीलिङ्गे विद्यमानस्य शब्दस्य। च इति अव्ययपदं भवति। गुणान्तायाः इति पञ्चम्यन्तं भवति, पञ्चमे विभक्तेः एकवचनान्तं संख्यायाः इत्यस्य विशेषणम्। प्रकृते क्रियों तृतीयसम्भवबीजात् कृशौ इत्यस्मात् क्रियः कृशौ इत्यनयोः अनुवर्तनं भवति। अव्यक्तानुकरणात् व्यजोरार्धः दनितौ डाच् इत्यस्मात् डाच् इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः, एतेषाञ्च अधिकारः अत्र भवति। ततः कथयति व्याख्याता। शेषपूर्णेन सूत्रं व्याचष्टे। क्रियों योग इति मूले पश्यन्तु। क्रियः योगे कृशौ डाच् स्यात्। द्विगुणा करोति क्षेत्रम्, अर्थात् गुणान्ता काचित् संख्या वर्तते, तस्याः नाम तादृशशब्दात् अथवा तादृशगुणान्तसंख्यावाचकात् शब्दात् क्रियः योगे नाम क्रियधातोः योगे सति कृष्यर्थे गम्यमाने डाच् प्रत्ययः भवति। द्विगुण डाच् करोति, डाचः अवशिष्यते, द्विगुणा करोति इति भवति इति वयं जानीमः। क्षेत्रकर्मकं द्विगुणं कर्षणं करोति इत्यर्थः इति। नाम तदेव क्षेत्रस्य कर्मविशेषः तत्र द्विगुणं कर्षणं करोति। सामान्यतया एतावत् कर्षणम् अपेक्षितं न, परन्तु धान्यस्य उत्तमतया प्राप्तिः भवतु तदर्थं द्विगुणितं कर्षणं करोति इति अर्थः। अत्रापि तदेव न, द्विगुणं करोति अथवा द्विगुणं कर्षणं करोति इति द्वितीयान्तात् अस्माभिः डाच् प्रत्ययः वक्तुं शक्यः। सम्यक्, एतावानेव विशेषः अस्मिन् सूत्रे भवति। अग्रे कथयति समयाच्च यापनायाम् इति। समयात् इति पञ्चम्यन्तं भवति, च इति अव्ययपदं भवति, यापनायाम् इति सप्तम्यन्तं भवति। तत्र तदेव क्रियों द्वितीयतृतीयसम्भवबीजात् कृशौ इत्यस्मात् क्रियः इति अनुवर्तते। अव्यक्तानुकरणात् द्व्यजपरार्धः दनितौ डाच् इत्यस्मात् डाच् इति। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः, एते च अधिकाराः अत्र लभ्यन्ते। एवं किल। ततः
सूत्रार्थः व्याख्याता कथयति कृषौ इति निवृत्तं नाम क्रियः इत्यस्य एव अत्र अनुवर्तनं भवति यतोहि यापनार्थः आरब्धः अतः एवं किल मूले अपि उक्तं कृषौ इति निवृत्तं क्रियों योगे डाच् स्यात् इत्युक्तं मूले कथयति व्याख्याता सूत्रार्थं समयशब्दात् यापनायां गम्यमानायां डाज् इत्यर्थः एवं खलु उदाहर्यते समया करोति तस्य अर्थं च कथयति कालं यापयति इत्यर्थः तर्हि समये डाच् करोति डाचः आवशिष्यते अतः समया करोति इति लभ्यते कथयति अतिक्रान्तं करोति इत्यर्थः ततः उक्तम् अद्य इदं कर्तव्यम् इत्युक्ते विघ्नं किञ्चित् आपाद्य कालक्षेपं करोति इति यावत् कस्मैचित् छात्राय वा जनाय वा नाम अद्य एतत् कार्यं कर्तव्यम् अस्ति तत् कार्यं न करोति किमपि विघ्नं तत्र आपाद्य विघ्नं तत्र बलात् आनीय वा कृत्वा वा विचिन्त्य वा उत्पाद्य वा वृथा कालक्षेपं करोति कालव्ययं करोति तत्र समया करोति किमर्थं समया करोषि भोः कार्यं कर्तव्यं खलु इति प्रयोगः भवितुमर्हति इति अयं विशेषः अस्मिन् सूत्रे भवति अग्रे उच्यते अग्रे सूत्रं वर्तते सपत्रनिष्पत्रादतिव्यथने सपत्रं च निष्पत्रं च सपत्रनिष्पत्रं तस्मात् सपत्रनिष्पत्रात् अतिव्यथने इति सप्तम्यन्तं भवति सपत्रनिष्पत्रात् इत्यत्र समाहारद्वन्द्वः भवति क्रियों द्वितीये तृतीये शम्भबीजात् कृषौ इत्यस्मात् क्रियः इत्यनुवर्तते अव्यक्तानुकरणात् द्व्यजवरार्धः डाच् इत्यस्मात् डाच् इत्यनुवर्तते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एते च अधिकाराः अत्र लभ्यन्ते व्याख्याता कथयति सपत्रशब्दात् निष्पत्रशब्दात् च अतिव्यथने डाच् इत्यर्थः अतिव्यधने इति कथयति एवं किल मूले पाठभेदः अस्ति अतिव्यथने इत्यपि पाठः वर्तते अतिव्यधने इत्यपि पाठः वर्तते अयं तु अतिव्यधने इति पाठं पुरस्कृत्य व्याख्याता कथयति व्यधताडने चतुर्थान्तः त थ द ध तवर्गस्य चतुर्थः वर्णः अत्र अन्ते भवति इति बोध्यम् अग्रे कथयति अतिक्रम्य वेदः अतिव्यधनम् एवं किल लक्ष्ये शराः पतन्ति अनेन इति पत्रम् अतिव्यधनं नाम तद् अतिपीडनं यदा गम्यमानं भवति तदा सपत्रशब्दात् निष्पत्रशब्दात् च कृधातोः योगे डाच् प्रत्ययः भवति इति अर्थः व्याख्याता कथयति लक्ष्ये शराः पतन्ति अनेन इति पत्रं शराणां पुङ्खगतः बर्हः इति एवं खलु शराणां पुङ्खगतः नाम पृष्ठभागे स्थितः बर्हविशेषः एवं खलु पुङ्ख नाम तद् तस्य पृष्ठतः भवति तत्र कश्चन भागविशेषः तत्र
सः सपत्रशब्देन अत्र विवक्षितः वर्तते इति भावः। तत्र उदाह्रियते भूतलमिति। अग्रे व्याख्याता किं कथयति? भूतलं नैव, आदौ मूले उदाहरणमस्ति, तत् पश्यामः। सपत्रा करोति मृगम् इत्यस्ति। कोऽर्थः? सपुङ्खशरप्रवेशेन सपत्रं करोति इति अर्थः। तदेव तत्र पत्रशब्दस्य च अर्थः उक्तः एव। लक्ष्यन्ते शराः पतन्ति अनेन इति पत्रं, लक्ष्ये शराः पतन्ति अनेन पत्रं। शराणां पुङ्खगतः बर्हः नाम पत्रविशेषः भवति शरेषु पृष्ठभागे, एवं तिर्यक्रूपेण भवति खलु। तस्य कारणात् शरः यः वर्तते, बाणः यः वर्तते, सः लक्ष्यं प्रति सम्यक्तया गच्छति इति भावः। तत्र विद्यमानः भागविशेषः पत्रम् इत्युच्यते। तर्हि सपत्रा करोति, सपत्र डाच् करोति, सपत्रा करोति इति सिद्धं। कोऽर्थः? मूले एव उक्तः, सपुङ्खशरप्रवेशेन सपत्रं करोति इत्यर्थः। नाम मृगे सपुङ्खशरः यः वर्तते, नाम पुङ्खसहितः शरः यः वर्तते, तस्य प्रवेशेन मृगस्य शरीरे तस्य प्रवेशेन तं मृगं, तस्य मृगस्य व्यधनं करोति अथवा उत्पीडनं पीडनं करोति, तस्मै कष्टं ददाति। अतः सपत्रा करोति मृगम् इति। निष्पत्रा करोति इत्यस्ति अग्रिमं रूपम्। तत्र कथयति? सपुङ्खस्य, नाम तत्र निष्पत्रशब्दात् करोतेः योगे सति डाच् प्रत्ययः, निष्पत्रा करोति इति तु सिद्ध्यति। अर्थं कथयति? अर्थविशेषः अस्ति। सपुङ्खशब्दस्य शरस्य अपरपार्श्वे निर्गमनात् निष्पत्रं करोति इत्यर्थः। नाम सपुङ्खस्य शरस्य अपरपार्श्वे निर्गमनात्, तथा सः बाणेन मृगं हन्तुं बाणं चालितवान्। यत् सपुङ्खस्य, नाम पुङ्खसहितः यः शरः वर्तते, तस्य अपरपार्श्वे निर्गमनात्, नाम तस्य उदरं वा हृदयं वा विच्छिद्य अपरभागं प्रति एव गच्छेत् बाणः। तथा शक्त्या बाणं चालयति अथवा तथा कौशलेन बाणं चालयति। निर्गमनात् निष्पत्रं करोति इत्यर्थः। अयमर्थः भवति, नाम निष्पत्रा करोति मृगम्, अर्थात् तस्मिन् बाणं प्रवेश्य एकस्मात् पक्षात् तस्य शरीरे प्रवेश्य तं बाणं परतः, अपरभागः यः वर्तते ततः निष्कासयति। चलनचित्रेषु भवन्तः पश्यन्ति खलु, सः भुषुण्ड्या ताडयति, तस्य हृदये गोलिका प्रविशति, पृष्ठभागात् बहिः निर्गच्छति, तथा वेगेन ताडयति। एवमेव कश्चन अयं महापुरुषः अथवा कश्चन महान् व्याधः तथा मृगेण सह व्यवहरति। दृश्यते लोके तथा। अतः तदनुगुणं प्रयोगाः अपि सन्ति, तेषाम् अन्वाख्यानं कर्तव्यम्। अग्रे कथयति अतिव्यधने किम्? अतिव्यधनम् इति नोच्यते चेत् किं? सपत्रं निष्पत्रं वा करोति भूतलम् इति। एवं खलु प्रकृते
भूतलं सपत्रं निष्पत्रं वा करोति। प्रकृते अतिव्यधनार्थः नास्ति। एवं खलु। यतोहि भूतलम् अस्ति तत्तु जडम् अस्ति, तस्य क्व वा अतिव्यथनम् उत्पीडनत्वं भवेत्। तत्र तु मृद् अस्ति। तत्र सपत्रं करोतु निष्पत्रं करोतु, निष्पत्रं तु यथा उक्तः अर्थः तद्वत् तस्य निष्पत्रत्वं भूतलस्य निष्पत्रत्वं सम्भवति वा इति द्रष्टव्यम्। अथवा पाताले किञ्चन रिक्तस्थलं वर्तते, ततः पूर्वं भूतलं वर्तते, एषः तथा बाणं चालयति यद् भूतलात् अपि भूतलं तद् विच्छिद्य एव बाणः अपरभागं प्रति पातालं प्रति प्राप्नोति इति वा काचित् सङ्गतिः तत्र कर्तव्या। परन्तु अत्र अतिव्यधनार्थः गम्यमानः नास्ति इति कृत्वा डाज् अपि न भवति इति भावः इति अयं विशेषः व्याख्याता कथयति। पुङ्खपर्यन्तं पुङ्खवर्जं वा शरप्रवेशेन सपत्रं निष्पत्रं वा भूतलं करोति इत्यर्थः। अस्य अर्थः कृत एव। अग्रे सूत्रं वर्तते। निष्कुलान् निष्कोषणे इति। प्रकृते पदद्वयं वर्तते। निष्कुलात् इति एकं, निष्कोषणे इति च अपरम्। निष्कुलात् इति सप्तमी विभक्तेः, क्षन्तव्यं पञ्चमी विभक्तेः एकवचनान्तं भवति। निष्कोषणे इति सप्तम्यन्तं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। ततः तदेव अत्र क्रियोद्वितीयतृतीयशम्भबीजात् कृशौ इत्यस्मात् सूत्रात् क्रियः इत्यनुवर्तते। अव्यक्तानुकरणात् व्यज्वरार्धः दन्तौ डाच् इत्यस्मात् डाच् इति च अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एते च अधिकाराः अत्र लभ्यन्ते। कथयति व्याख्याता। डाज् इति शेषः नाम कोऽर्थः? निष्कुल इति शब्दात् निष्कोषणार्थे विद्यमानात्। तत्र डाच् इति प्रत्ययः भवति क्रियः योगे। निष्कोषणम् इत्यस्य अर्थं कथयति। निष्कोषणम् अन्तर्गतावयवानां बहिष्करणं वा। अन्तः कस्यचित् शरीरिणः, नाम मानवशरीरी एव इति न, मानवः एव न, शरीरं तु कस्यापि सम्भवति, जडवस्तुनः वा अथवा सचेतनस्य वा। तर्हि किमुच्यते? अन्तर्गतावयवानां बहिःकरणं भवति। किं? निष्कोषणं। पश्यन्तु, निष्कुला करोति दाढिमम्, एतादृशानि उदाहरणानि दातव्यानि। एवं किल? निष्कुला करोति दाढिमम्। कोऽर्थः? निर्गतं कुलं यस्मात् इति बहुव्रीहिः। कुलशब्दश्च अन्तरवयवसमूहे वर्तते, तदाह निर्गतमित्यादि। मूले निर्गतं कुलम् अन्तरवयवानां समूहः यस्मात् इति बहुव्रीहिः। क्व? निष्कुलात् इत्यत्र। तादृशबहुव्रीहिः समासात् प्रकृते डाच् प्रत्ययः भवति। दाढिमः भवति खलु, फलविशेषः। तस्य तथा रीत्या आवरणस्य अपाकरणं वा
अथवा कर्तनपूर्वकं तथा आवरणस्य अपाकरणं कुर्वन्नस्ति एषः कश्चन, यत् तस्य अन्तः अवयवाः ये वर्तन्ते, अन्तः अवयवाः के वर्तन्ते, तत्र बीजानि भवन्ति खलु, रक्तबीजानि, तानि बहिरायान्ति। सा प्रक्रिया निष्कुला करोति, एवं रीत्या वक्तुं शक्यते। प्रकारान्तरेण अपि शक्यते। केचन मांसाहारिणः कुक्कुटं छागं वा निष्कुला कुर्वन्ति। कदाचित् वयं शाकाहारिणः तत्र आम्रं निष्कुला कुर्मः, दाडिमं निष्कुला कुर्मः, तस्य अन्तरवयवानां खादनं कुर्मः इति भावः। समीचीनम्। ततः अस्मिन् सूत्रे एतावानेव विशेषः वर्तते। मूले तदेव डाच् करोति, निष्कुला करोति इति सिद्धं भवत्येव। अग्रे सूत्रं वर्तते सुखप्रियादानुलोम्ये इति। सूत्रे द्वे पदे स्तः। सुखप्रियात् पञ्चम्यन्तम्, आनुलोम्ये सप्तम्यन्तम्। तत्र सुखञ्च प्रियञ्च सुखप्रियं, तस्मात् सुखप्रियात् इत्येवं रीत्या तत्र इदं नाम पञ्चम्यन्तम् अवगन्तव्यं समाहारद्वन्द्वात्। आनुलोम्ये इति सप्तम्यन्तं भवति। अनुलोम्नः भावः आनुलोम्यं। प्रकृते क्रियों द्वितीय तृतीय शम्भबीजात् कृषौ इत्यस्मात् सूत्रात् तत्र क्रियः अनुवर्तनं भवति। अव्यक्तानुकरणात् द्विजवरार्धादनितौ डाच् इत्यस्मात् डाच् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः, एतेषां च अत्र अधिकारो भवति। एवं किल। मूले तु साक्षात् उदाहरणमेव दत्तं, व्याख्यात्रा उच्यमानः अस्ति अर्थः। सुखशब्दात् प्रियशब्दात् च आनुलोम्ये गम्ये डाच् स्यात् इत्यर्थः। आनुलोम्यं नाम तदेव अनुकूलाचरणेन आनन्दयति, अनुकूलाचरणम् इति मूले पश्यन्तु। उदाहरणानि आदौ साधितानि। उदाहरणद्वयम् एव सम्भवति अत्र, यतोहि शब्दद्वयमेव अत्र पठितं वर्तते। अतः सुखा करोति प्रिया करोति गुरुं व्याख्याता कथयति। आराध्य गुरुवादिचित्तानुवर्तनम् आनुलोम्यम्। आनुलोम्यस्य अर्थं कथयति। नाम आराध्याः वर्तन्ते गुरुवादयः, गुरुः अतिथिः इत्यादयः, तेषां तेषां चित्तानुसारम् अनुवर्तनं करोति, तथा व्यवहारं करोति, तथा वर्तनं करोति। वर्तनं यद् भवति तद् वर्तनम् आनुलोम्यम् इत्युच्यते। सुखा करोति, सुख डाच् कृ अथवा करोति, प्रिय डाच् करोति, प्रिया करोति, सुखा करोति गुरुम् इति कथयति अग्रे। चित्तानुवर्तनेन गुरुं सुखसम्पन्नं प्रियसम्पन्नं च करोति इति अर्थः। नाम स्वकीयेन उत्तमेन व्यवहारेण गुरौ तोषं जनयति, गुरौ प्रियत्वं जनयति। इति भावः। तदाह अनुकूलेति, मूले उक्तमेव खलु, अनुकूलाचरणेन आनन्दयति इत्यर्थः। आहत्य उदाहरणद्वयस्यापि अयमर्थो भवति।
ततः अग्रे सूत्रमत्र पठ्यते। दुःखात् प्रातिलोम्ये इति। सूत्रे द्वे पदे स्तः। दुःखात् पञ्चम्यन्तं, प्रातिलोम्ये इत्यपि इति सप्तम्यन्तम्। आनुलोम्य इत्यस्य विपरीतार्थः प्रातिलोम्यं। प्रकृतेपि तदेव। क्रियो द्वितीयतृतीयशम्भबीजात् कृषौ इत्यस्मात् क्रियः इत्यस्य पदस्य अव्यक्तानुकरणाद्व्यजवरार्धः द्व्यजवरार्धः दनितौ डाच् इत्यस्मात् डाच् इत्यस्य प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः इत्यस्मात् च एते च अधिकाराः अत्र लभ्यन्ते। व्याख्याता कथयति डाज् इति शेषः। मूले तु उदाहरणानि एव दत्तानि। प्रातिलोम्यम् इत्यस्य अर्थं च कथयति व्याख्याता। आराध्यप्रतिकूलाचरणं प्रातिलोम्यं नाम गुरुवादि यद् आराध्यं गुरुवादयः आराध्याः ये वर्तन्ते तेषां यत् प्रतिकूलं वर्तते, ते यन्न इच्छन्ति तादृशम् आचरणं प्रातिलोम्यं भवति। अन्यत् पूर्ववत्, अन्यत् सर्वमपि पूर्ववत् भवति। नाम तदेव दुःखडाच् करोति, दुःखा करोति स्वामिनं। स्वामी यः कोऽपि भवितुमर्हति, यः आराध्यो भवति। राजादिः मूले उक्तं पीडयति इत्यर्थः। नाम पीडयति, दुःखं ददाति इति एतावान् विशेषः अस्मिन् सूत्रे भवति। ततः शूलात् पाके इत्यस्ति अग्रे। शूलात् इति पञ्चम्यन्तं भवति, पाके इति सप्तम्यन्तं भवति। समीचीनम्। प्रकृते तदेव क्रियो द्वितीयतृतीयशम्भबीजात् कृषौ इत्यस्मात् क्रियः अव्यक्तानुकरणात् व्यजवरार्धः दनितौ डाच् इत्यस्मात् सूत्रात् डाच् इति अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एते च अनुवर्तन्ते। कोऽर्थः? नाम शूलशब्दात् पाकार्थे गम्यमाने, एवं खलु। नाम पाकार्थे गम्यमाने शूलशब्दात् क्रिय धातोः योगे डाच् प्रत्ययः भवति इति। शूला करोति इति मूले पश्यन्तु। शूला करोति मांसम्। शूलेन पचति इत्यर्थः। कथयति अत्र करोति पाके, करोतिः पाके वर्तते। नाम करोति इति धातुः यः वर्तते सः पाकार्थे वर्तते इति भावः। तदाह शूलेन पचति इत्यर्थः। शूलं नाम शस्त्रविशेषः, तस्योपरि मांसं संस्थाप्य पचति। मांसशब्दस्य अर्थः च आयुर्वेदे केवलस्य रक्तमज्जाभिः निर्मितस्य मेदोविशेषस्य एव नाम इति न। कानिचन शाकानि फलानि अपि तादृशानि भवन्ति, तेषां त्वकः बीजाच्च उपरि विद्यमानः सुकोमलः भागः अपि मांसशब्दवाच्यः अस्ति आयुर्वेदे। तस्य अपि परिपाकार्थं नाम शूलस्य उपरि एवं स्थापयन्ति, स्थापयित्वा अग्नौ परिताप्य तद् पक्वं यदा भवति, स्वादयोग्यं यदा भवति तदा खादन्ति। ये तु मांसाहारिणः ते तु तदेव गवादीनां कर्तनं कृत्वा तदेव शूले संस्थाप्य अग्नौ परिताप्य पक्वं कृत्वा ततः खादन्ति। स तु अधर्मः एव। यद्यपि धर्माधर्मचर्चा अत्र नास्ति, वयं तु शब्दान् व्याख्यानं कुर्वन्तः स्मः, तथापि अस्तु। अग्रे सूत्रं प्रविशामः। सूत्रं वर्तते सत्यादशपथे इति। सत्यात् अशपथे,
सत्यादशपथे सत्यात् अशपथे सत्यात् इति पञ्चम्यन्तं वर्तते अशपथे इति सप्तम्यन्तं न शपथम् अशपथम् इति सम्यक् क्रियों द्वितीयतृतीयसम्भवीजात् कृशौ इत्यस्मात् क्रियः इत्यनुवर्तते अव्यक्तानुकरणात् द्वजवरार्धजनितौडाच् इत्यस्मात् डाज् इत्यनुवर्तते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एते च अधिकाराः अत्र लभ्यन्ते समीचीनम् अशपथार्थे गम्यमाने अथवा शपथार्थः यदा न गम्यमानः भवति तदा सत्यशब्दात् कृधातोः योगे डाच् इति प्रत्ययः भवति तदेव कथयति व्याख्याता डाच् इति शेषः उदाह्रियते सत्याकरोति भाण्डमिति मूले पश्यन्तु सत्याकरोति भाण्डं वणिक् सत्यडाच् करोति सत्याकरोति भाण्डं वणिक् नाम अशपथार्थः अत्र वर्तते अर्थात् तदेव अग्रे उच्यते क्रेतव्यमिति तथ्यं करोति इत्यर्थः एवं खलु कथञ्चित् क्रेतव्यं वर्तते इति तथ्यं करोति कथयति रत्नादिद्रव्यजातम् इत्यर्थः सत्यं करोति भाण्डं रत्नादिद्रव्येण सत्यशब्दः अत्र तथ्ये वर्तते सत्यं तथ्यं मृतं सम्यक् इत्यमरः रत्नादिद्रव्यजातम् एतद् भाण्डं करोति इति नाम भाण्डं नाम पात्रविशेषः एवं खलु तत्र तदेव उक्तं खलु क्रेतव्यं तथ्यं करोति इत्यर्थः नाम तस्य पात्रविशेषस्य तथ्यान्तनं करोति नाम एतस्य एतावद् मूल्यं वर्तते क्रेतव्यम् अस्ति अतः एतावतस्य मूल्यं वर्तते एतावद् दास्यामि किं दास्यति वा एतावदस्य मूल्यं भवति मया एतस्य तुलया तोलनं कृत्वा सर्वोपि व्यवहारः कृतः दृष्टः एतावत् मूल्यम् अस्य भवति एतावत् भवान् स्वीकरोतु ददातु भाण्डम् अथवा भाण्डं ददातु अस्य स्थाने किमपि अन्यत् स्वीकरोतु एवं वस्तूनां दानादानं भवति खलु भवान् एतत् भाण्डं ददाति चेत् अस्य एतावत् मूल्यं भवति तद् मूल्यं मत्तः किमपि वस्तु स्वीकृत्य भवता प्राप्तुं शक्यम् इति एतादृशं तथ्याङ्कनम् अथवा तस्य भाण्डविशेषस्य मूल्यनिर्धारणं करोति इति एतादृश अशपथार्थे नाम शपथार्थः अत्र नास्ति गम्यमाने डाच् प्रत्ययः सत्यशब्दात् भवति इति भावः क्रेतव्यमिति व्याख्याता कथयति एतावता एव मूल्येन इदं क्रयणार्हं नातोऽधिकमूल्येन इत्येवं यथाभूतार्थं वदति इत्यर्थः नाम इदम् एतावता मूल्येन एव क्रेतुं योग्यं वर्तते इतोपि अधिकं मूल्यं तु अत्र न दीयते इति यथाभूतार्थम् अर्थं वर्तते नाम यथा वर्तते यथार्थं यद् वर्तते यथा तस्य परिमाणादिकं वर्तते तदनुगुणं कथयति इत्यर्थः शपथे तु सत्यं करोति विप्रः तत्र तु डाच् न भवति सत्यं करोति विप्रः नाम ब्राह्मणः विप्रः नाम ब्राह्मणः यः वर्तते सः शपथस्य स्वीकारं करोति नाम तत्र सत्यार्थे शपथशब्दः शपथार्थे सत्यार्थः प्रयुक्तः एवं खलु
तत्र शपथञ्च तन्नाम सङ्कल्पविशेषः एवं किल। सत्यस्य अवधारणं करोति इति भावः। तर्हि अत्र शपथार्थः वर्तते, अतः डाच् न भवति, अशपथार्थे एव डाच् भवति। स च अर्थः अस्माभिः उदाहरणमुखेन दृष्ट एव इति एतावान् विशेषः अस्मिन् सूत्रे भवति। तद्धितप्रकरणस्य अन्तिमं सूत्रं पठामः। मद्रात् परिवापणे इत्यस्ति। मद्रात् इति पञ्चम्यन्तं भवति, परिवापणे इति सप्तम्यन्तं भवति। प्रकृते अपि तदेव क्रियों द्वितीयतृतीयसम्भवीजात् कृषौ इत्यस्मात् क्रियः इत्यनुवर्तते। अव्यक्तानुकरणात् द्व्यजवरार्धः दनितौ डाच् इत्यस्मात् डाच् इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एतेषां च अधिकारः अत्र भवति। सूत्रस्य अर्थः ज्ञेयः। तदर्थं मूले पश्यन्तु किं कथयति। मद्रशब्दो मङ्गलार्थः व्याख्याता तत्र कथयति। ततः पूर्वं डाज् इति शेषः इत्युच्यते, नाम मद्रशब्दात् डाच् भवति, परन्तु अर्थः कः कस्मिन् अर्थे इति कथयति। मद्रशब्दः मङ्गलार्थः नाम मङ्गलशब्दः मङ्गलपर्यायः इत्यर्थः। मङ्गलार्थे अपि प्रयुज्यते मद्रशब्दः। तर्हि परिवापणं नाम किं? मूले उक्तं परिवापणं मुण्डनं व्याख्यात्रा तत्रापि इङ्गितं कृतं। परिवापणं मुण्डनमिति केशान् वपते इत्यादौ तथा दर्शनादिति भावः इति। एवं खलु मुण्डनसंस्कारः भवति खलु, चूडाकर्म यदुच्यते तत् परिवापणम् इत्युच्यते। तद् मङ्गलकर्म एव भवति। संस्कारेषु कश्चन विधीयमानं शुभकर्म अथवा विधीयमानः शुभकर्मविशेषः। एवं खलु परिवापणं अग्रे उक्तमेव खलु। केशान् वपते इत्यादौ तथा दर्शनात् नाम तथा केशान् वपते इत्यादिषु प्रयोगेषु तत्र माङ्गल्यं दृश्यते इति भावः। माङ्गल्यमुण्डनेन इति मूले पश्यन्तु। माङ्गल्यमुण्डनेन संस्करोति इत्यर्थः, चौलेन इत्यर्थः। केशान् वपते नाम केशान् कर्तयति इति यद्गतपङ्क्तौ उक्तम्। अर्थः विस्तरेण उक्तः एव। माङ्गल्यमुण्डनेन चौलेन इत्यर्थः। मुण्डने नाम चौलेन नाम तदेव चौलकर्म अथवा तदेव चौडकर्म चूडाकर्म वा यथा उपनयनसमये ब्रह्मचारिणां भवति तद्वत्। अतः मद्रडाच् करोति, मद्रा करोति माणवकम् इत्यपि भवितुम् अर्हति। अत्र वार्तिकं किं भद्रा चेति वक्तव्यं। भद्रशब्दादपि डाच् वक्तव्यः। अर्थः प्रागवत् नाम परिवापणार्थे एव भद्रशब्दादपि अयं डाच् प्रत्ययः वक्तव्यः। अतः भद्रडाच् करोति, भद्रा करोति। परिवापणे किं भद्रं करोति, मद्रं करोति, भद्रं करोति। नाम यत्र तु परिवापणार्थः नास्ति, केवलः मङ्गलार्थः एव वर्तते, तत्र तु डाच् न भवति। अतः मद्रं करोति, भद्रं करोति इत्येव वक्तव्यं। व्याख्याता कथयति क्षेमं करोति इत्यर्थः। अत्र परिवापणस्य अप्रतीतेर्न डाच् इति भावः। परिवापणस्य प्रतीतिरेव अत्र नास्ति, अतः
डाजपि अत्र न भवति इति अर्थः, इति भावः ग्राह्यः। समीचीनं। व्याख्याता अग्रे कथयति, इति श्रीवासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदीव्याख्यायां बालमनोरमायां तद्धितप्रकरणं समाप्तं। मूलेऽपि उक्तम् इति स्वार्थिकप्रकरणम् इति तद्धिताः। तर्हि मित्राणि, अखिलं तद्धितप्रकरणम् अस्माभिः पठितं। तत्र महत्कार्यमिदं भवति, यतोहि अष्टाध्याय्यां बृहत्तमं प्रकरणं नाम तद्धितप्रकरणमेव। ततश्च यद्यपि पञ्चमाध्यायस्य चतुर्थः पादः अत्र सम्पन्नतां न गतः, इतोपि अग्रे अस्ति, परन्तु तत्सम्बन्धीनि कानिचन सूत्राणि अस्माभिः पठितानि, कानिचन पठिष्यन्ते। समासान्तसूत्राणाम् अधिकारः इतः आरब्धो भवति। समासान्ताः प्रायशः अस्माभिः समासप्रपञ्चने दृष्टाः। समीचीनम्। अद्यतनपाठः एतत् प्रकरणं च वयम् अत्रैव उपसंहरामः। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु स्वार्थिकप्रकरणस्यास्य अन्तिमस्य प्रकरणस्य अस्य अन्तिमः पाठः 19 पाठः एषः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।